सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं सा
साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्नि चौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते
लक्ष्मी मपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मी मपुत्रं पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो
वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु च सर्वपापहरं लक्ष्मीः सर्वसिद्धिप्रदायिनीं साधकः लभते सर्वं पठेत् स्तोत्रं निरन्तरं दरिद्रो लभते लक्ष्मीमपुत्रः पुत्रवान् भवेत् धन्यो यशस्वी शत्रुघ्नो वह्निचौरभयेषु